प्रणम्या यासिरसा देवं गौरीपुत्रं विनायकं भक्ताभासं स्मरे नित्यम् आयुक्कामार्धसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजभद्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विगडमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम् हालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् स्वादसहितानि नामानि त्रिसन्ध्य पटे पटेन्नरः न चाविघ्नभयम् तस्या सर्वसिद्धिकारकं प्रभो विद्यार्थी लभते विद्यां लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलम् लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः भ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनासन गणेशस्तोत्रम् सम्पू